प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनी तथा सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्रीति नवदुर्गाः प्रकीर्तिताः। उक्तन्येतानि नवानि ब्रह्मणैव महात्मना प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी।